सरस्वत्यै नमः। अविघ्नमस्तु। अस्य श्रीचण्डीकवचस्य ब्रह्मा ऋषिः अनुष्टोच्छन्दः चामुण्डा देवता अङ्गन्यासोक्तमातरो बीजम् दिग्बन्धदेवतास्तत्त्वम् श्रीजगदम्बा प्रीत्यर्थे सप्तशती पाठाङ्गजपे विनियोगः। ॐ नमश्चण्डिकायै। ॐ मार्कण्डेय उवाच ॐ यद्गुह्यम् परमम् लोके सर्वरक्षाकरम् नृणाम् यन्न कस्यचिदाख्यातम् तन्मे ब्रूहि पितामह। ब्रह्मोवाच अस्ति गुह्यतमम् विप्र सर्वभूतोपकारकम् देव्यास्तु कवचम् पुण्यम् तच्छृणुष्व महामुने। प्रथमम् शैलपुत्री द्वितीयम् ब्रह्मचारिणी तृतीयम् चन्द्रघण्टेति कूष्माण्डेति चतुर्थकम् पञ्चमम् स्कन्दमातेति षष्ठम् कात्यायनीति च सप्तमम् कालरात्रिश्च महागौरेति चाष्टमम् नवमम् सिद्धिदात्री च नवदुर्गाः प्रकीर्तिताः। उक्तान्येतानि नामानि ब्रह्मणैव महात्मना अग्निना दह्यमानस्तु शत्रुमध्ये गतोरणे विषमे दुर्गमे चैव भयार्ताः शरणम् गताः न तेषाम् जायते किञ्चिदशुभम् रणसङ्कटे नापदम् तस्य पश्यामि शोकदुःखभयम् न हि यैस्तु भक्त्या स्मृता नूनम् तेषाम् सिद्धिः प्रजायते। प्रेतसंस्थातु चामुण्डा वाराही महिषासना ऐन्द्री गजसमारूढा वैष्णवी गरुडासना माहेश्वरे वृषारूढा कौमारे शिखिवाहना ब्राह्मी हंससमारूढा सर्वाभरणभूषिता नानाभरणशोभाढ्या नानारत्नोपशोभिता दृश्यन्ते रथमारूढा देव्यः क्रोधसमाकुलाः शङ्खम् चक्रम् गदाम् शक्तिम् हलम् च मुसलायुधम् खेटकम् तोमरम् चैव परशुम् पाशमेव च कुन्तायुधम् त्रिशूलम् च शार्ङ्गमायुधमुत्तमम् दैत्यानाम् देहनाशाय भक्तानामभयाय च धारयन्त्यायुधानेत्थम् देवानाम् च हिताय वै महाबले महोत्साहे महाभयविनाशिने त्राहि माम् देवि दुष्प्रेक्ष्ये शत्रूणाम् भयवर्धिने प्राच्याम् रक्षतु मामैन्द्रे आग्नेयामग्निदेवता दक्षिणेवतु वाराही नैऋत्याम् खड्गधारिणे प्रतेच्याम् वारुणे रक्षे द्वायव्याम् मृगवाहिनी उदेत्याम् रक्षकौबेरे ईशान्याम् शूलधारिणी ऊर्ध्वम् ब्रह्माणि मे रक्षे दधस्ताद्वैष्णवी तथा एवम् दश दिशो रक्षे चामुण्डा शववाहना जया मे अग्रतस्थातो विजया स्थातु पृष्ठतः अजिता वामपार्श्वे तो दक्षिणे च पराजिता
शिखाम् मे द्योतिने रक्षेदुमामूर्ध्निव्यवस्थिता मालाधरे ललाटे च भ्रुवौ रक्षेद्यशस्विनी त्रिनेत्रा च भ्रुवोर्मध्ये यमघण्टा च नासिके शङ्खिने चक्षुषोर्मध्ये श्रोत्रयोर्द्वारवासिनी कपोलौ कालिका रक्षेत्कर्णमूले तुषाङ्गरे नासिकायाम् सुगन्धा च उत्तरोष्ठे च चर्चिका अधरे चामृतकला जिह्वायाम् च सरस्वती दन्तान् रक्षतु कौमारी कण्ठमध्ये तु चण्डिका खण्डिकाम् चित्रघण्टा च महामाया च तालुके कामाक्षी चिबुकम् रक्षेद्वाचम् मे सर्वमङ्गला ग्रीवायाम् भद्रकाली च पृष्ठवंशे धनुर्धरे नीलग्रीवा बहिः कण्ठे नलिकाम् नलकोबरे खड्गधारिण्युभौ स्कन्धौ बाहो मे वज्रधारिणी हस्तयोर्दण्डिनी रक्षेदम्बिका चाङ्गुलेस्तथा नखाञ्छूलेश्वरे रक्षेत् कुक्षौ रक्षेन्नलेश्वरी स्तनौ रक्षेन्महालक्ष्मीम् मनश्शोकविनाशिनी हृदयम् ललिता देवी उदरम् शूलधारिणी नाभौ च कामिने रक्षेत् गुह्यम् गुह्येश्वरे तथा कट्याम् भगवती रक्षेज्जानुनी विन्ध्यवासिनी भूतनाथा च मेढ्रमे ऊरो महिषवाहिनी जङ्घे महाबला प्रोक्ता सर्वकामप्रदायिनी गुल्फयोर्नारसिंही च पादौ चामिततेजसी पादाङ्गुले श्रीर्मे रक्षेत् पादाधस्थलवासिनी नखान्दंष्ट्राकराले च केशांश्चैवोर्ध्वकेशिनी रोमकूपेषु कौबेरे त्वचम् वागीश्वरी तथा रक्तमज्जावसा मांसान्यस्थिमेदांसि पार्वती अन्त्राणि कालरात्रिश्च पित्तम् च मुकुटेश्वरी पद्मावते पद्मकोशे कफे चोडामणिस्तथा ज्वालामुखे नखज्वालामभेद्या सर्वसन्धिषु शुक्रम् ब्रह्माणि मे रक्षेच्छायाम् छत्रेश्वरे तथा अहङ्कारम् मनोबुद्धिम् रक्ष मे धर्मचारिणी प्राणापानो तथा व्यानम् समानो दानमेव च यशः कीर्तिम् च लक्ष्मीम् च सदा रक्षतु वैष्णवी गोत्रमिन्द्राणि मे रक्षेत् पशून्मे रक्ष चण्डिके पुत्रान् रक्षेन्महालक्ष्मीर्भार्याम् रक्षतु भैरवे मार्गम् क्षेमकरे रक्षेद्विजया सर्वतः स्थिता रक्षाहीनम् तु यस्थानम् वर्जितम् कवचेन तु तत्सर्वम् रक्ष मे देवी जयन्ते पापनाशिनी पदमेकम् न गच्छेत्तो यदीच्छेच्छुभमात्मनः कवचेनावृतो नित्यम् यत्र यत्राधिगच्छति तत्र तत्रार्थलाभश्च विजयः सर्वकामिकः यय्यै कामयते कामम् तम् प्राप्नोति निश्चितम् परमैश्वर्यमतुलम् प्राप्स्यते भूतले पुमान्
निर्भयो जायते मर्त्यः सङ्ग्रामेष्वपराजितः त्रैलोक्ये तु भवेत् पूज्यः कवचेनावृतः पुमान् इदम् तु देव्याः कवचम् देवानामपि दुर्लभम् यः पठेत् प्रयतो नित्यम् त्रिसन्ध्यम् श्रद्धयान्वितः दैवी कला भवेत् तस्य त्रैलोक्येऽप्यपराजितः देवेद्वर्षशतम् साग्रमपमृत्युविवर्जितः नश्यन्ति व्याधयः सर्वे लूता विस्फोटकादयः स्थावरम् जङ्गमम् वापि कृत्रिमम् चापि यद्विषम् आभिचाराणि सर्वाणि मन्त्रयन्त्राणि भूतले भूचराः खेचराश्चैव जलजाश्चोपदेशिकाः सहजात्कुलजा मालाः शाकिनी तथा अन्तरिक्षचरा घोरा डाकिन्यश्च महाबलाः ग्रहभूतपिशाचाश्च यक्षगन्धर्वराक्षसाः ब्रह्मराक्षसवेतालाः कूष्माण्डाभैरवादयः नश्यन्ति दर्शनात् तस्य कवचे हृदि संस्थिते मानोन्नतिर्भवेद्राज्ञस्तेजो वृद्धिकरम् परम् यशसा वर्धते सोऽपि कीर्तिमण्डितभूतले जपेत् सप्तशतीम् चण्डीम् कृत्वा तु कवचम् पुरा यावद्भूमण्डलम् धत्ते सशैलवनकाननम् तावत्तिष्ठति मेदिन्याम् सन्ततिः पुत्रपौत्रिकी देहान्ते परमम् स्थानं यत्सुरेरपि दुर्लभम् प्राप्नोति पुरुषो नित्यम् महामाया प्रसादतः वाराहपुराणे हरिहरब्रह्म विरचितम् देव्याः कवचम् अस्य श्री अर्गला स्तोत्रमन्त्रस्य विष्णुर्षिः अनुष्टुप्छन्दः श्रीमहालक्ष्मीर्देवता श्रीजगदम्बा प्रीतये सप्तशते पाठाङ्गजपे विनियोगः ॐ नमश्चण्डिकायै जयन्ती मङ्गलाकाली भद्रकाली कपालिनी दुर्गा क्षमा शिवा धात्री स्वाहा स्वधा नमोऽस्तु ते मधुकैटभविद्रावि विधातृवरदे नमः रूपम् देहि जयम् देहि यशो देहि द्विषो जहि महिषासुरनिर्नाश विधातृवरदे नमः रूपम् देहि जयम् देहि यशो देहि द्विषो जहि वन्दिताङ्घ्रियुगे देवी सर्वसौभाग्यदायिनी रूपम् देहि जयम् देहि यशो देहि द्विषो जहि रक्तबीजवधे देवी चण्डमुण्डविनाशिनी रूपम् देहि जयम् देहि यशो देहि द्विषो जहि अचिन्त्यरूपचरिते सर्वशत्रुविनाशिनी रूपम् देहि जयम् देहि यशो देहि द्विषो जहि ततेभ्यः सर्वदा भक्त्या चण्डिके दुरितापहे रूपम् देहि जयम् देहि यशो देहि द्विषो जहि तुवद्भ्यो भक्तिपूर्वम् त्वाम् चण्डिके व्याधिनाशिनी रूपम् देहि जयम् देहि यशो देहि द्विषो जहि
चण्डिके सततम् ये त्वाम् अर्चयन्तेह भक्तितः रूपम् देहि जयम् देहि यशो देहि द्विषो जहि देहि सौभाग्यमारोग्यम् देहि देवि परम् सुखम् रूपम् देहि जयम् देहि यशो देहि द्विषो जहि विधेहि द्विषदान्नाशम् विधेहि बलमुच्चकैः रूपम् देहि जयम् देहि यशो देहि द्विषो जहि विधेहि देवि कल्याणम् विधेहि परमाम् श्रियम् रूपम् देहि जयम् देहि यशो देहि द्विषो जहि विद्यावन्तम् यशस्वन्तम् लक्ष्मीवन्तम् जनम् कुरु रूपम् देहि जयम् देहि यशो देहि द्विषो जहि प्रचण्डदैत्यदर्पघ्ने चण्डिके प्रणदाय मे रूपम् देहि जयम् देहि यशो देहि द्विषो जहि चतुर्भुजे चतुर्वक्त्र संस्तुते परमेश्वरी रूपम् देहि जयम् देहि यशो देहि द्विषो जहि कृष्णेन संस्तुते देवी शश्वद्भक्त्या त्वमम्बिके रूपम् देहि जयम् देहि यशो देहि द्विषो जहि हिमाचलसुतानाथ संस्तुते परमेश्वरी रूपम् देहि जयम् देहि यशो देहि द्विषो जहि सुरासुरशिरोरत्न निघृष्टचरणेऽम्बिके रूपम् देहि जयम् देहि यशो देहि द्विषो जहि इन्द्राणीपति सद्भाव पूजिते परमेश्वरी रूपम् देहि जयम् देहि यशो देहि द्विषो जहि देवि भक्तजनोद्दाम दत्तानन्दोदयेऽम्बिके रूपम् देहि जयम् देहि यशो देहि द्विषो जहि पुत्रान् देहि धनम् देहि सर्वकामांश्च देहि मे रूपम् देहि जयम् देहि यशो देहि द्विषो जहि पत्नीम् मनोरमाम् देहि मनोवृत्तानुसारिणीम् तारिणी दुर्गसंसार सागरस्य कुलोद्भवाम् इदम् स्तोत्रम् पठित्वा तु महास्तोत्रम् पठेन्नरः स तु सप्तशती सङ्ख्या वरमाप्नोति संवदाम् मार्कण्डेयपुराणे अर्गलास्तोत्रम् अस्य श्रीकीलकस्तोत्रमन्त्रस्य शिवऋषिः अनुष्टुप्छन्दः श्रीमहासरस्वती देवता श्रीजगदम्बा प्रीत्यर्थम् सप्तशते पाठाङ्गजपे विनियोगः ॐ नमश्चण्डिकायै ॐ मार्कण्डेय उवाच विशुद्धज्ञानदेहाय त्रिवेदी दिव्यचक्षुषे श्रेयः प्राप्तिनिमित्ताय नमः सोमार्थधारिणे सर्वमेतद्विनायस्तु मन्त्राणामपि कीलकम् सोऽपि क्षेममवाप्नोति सततम् जाप्य तत्परः सिद्ध्यन्त्युच्चाटनादीनि वस्तूनि सकलान्यपि एतेन स्तुवताम् नित्यम् स्तोत्रमात्रेण सिद्ध्यति न मन्त्रो नौषधम् तत्र न किञ्चिदपि विद्यते विना जाप्येन सिद्ध्येत सर्वमुच्चाटनादिकम् समग्राण्यपि सिद्ध्यन्ति लोकशङ्कामिमाम् हरः
कृत्वा निमन्त्रयामास सर्वमेवमिदम् शुभम् स्तोत्रम् वै चण्डिकायास्तु तच्च गुह्यम् चकारसः समाप्तिर्न च पुण्यस्य तायथावन्नियन्त्रणाम् सोऽपि क्षेममवाप्नोति सर्वमेव न संशयः कृष्णायाम् वा चतुर्दश्यामष्टम्याम् वा समाहितः ददाति प्रतिगृह्णाति नान्यथैषा प्रसीदति इत्थम् रूपेण कीलेन महादेवेन कीलितम् यो निष्कीलाम् विधायैनाम् नित्यम् जपति सुस्फुटम् स सिद्धः स गणः सोऽपि गन्धर्वो जायते वने न चैवाप्यटनस्तस्य भयम् क्वापि जायते नापमृत्युवशं याति मृतो मोक्षमवाप्नुयात् ज्ञात्वा प्रारभ्य कुर्वेत ह्यकुर्वाणो विनश्यति ततो ज्ञात्वैव सम्पन्नमिदम् प्रारभ्यते बुधैः सौभाग्यादि च यत्किञ्चित् दृश्यते ललनाजने तत्सर्वम् तत्प्रसादेन तेन जाप्यमिदम् शुभम् शनैस्तु जप्यमानेऽस्मिन् स्तोत्रे सम्पत्तिरुच्चकैः भवत्येव समग्रापि ततः प्रारभ्यमेव तत् ऐश्वर्यम् यत्प्रसादेन सौभाग्यारोग्यसम्पदः शत्रुहानिः परो मोक्षस्तूयते सा न किञ्जनैः भगवत्याः कीलकस्तोत्रम् रात्रीति सूक्तस्य कुशिकर्षिः गायत्री छन्दः रात्रिर्देवता श्रीजगदम्बा प्रीत्यर्थे सप्तशती पाठादौ जपे विनियोगः ॐ रात्रे व्यख्यदायते पूर्वोत्रा देव्या अक्षभिः विश्वा अधिश्रियोऽधिता पूर्वप्रामर्त्या निवतो देव्यो उद्वताः ज्योतिषाबाधते तमाः निरुस्वसारमस्कृतोषसम् देव्या आयति अपेदोहासते तमाः सा नो अद्य यस्या वयम् नितेयामन्नविक्ष्महि वृक्षेण वासतिम् वयाः निग्रामासो अविक्षत निपद्वन्तो निपक्षिणाः निश्येनासश्चिदर्थिनाः यावयाः प्रज्ञा अम्ब्रकम् यवयस्तेन मोर्म्ये अथानः सुतरा आभवा उपामापेऽपि सप्तमः कृष्णम् व्यक्तमस्थिता उषाऋणे वायातया उपाते गा इवाकारम् वृणीष्वदोहितर्दिवः रात्रिस्तो मन्न जिज्ञुषे प्रथमचरित्रस्य ब्रह्मा ऋषिः गायत्री छन्दः महाकाली देवता नन्दाशक्तिः रक्तदन्तिका बीजम् अग्निस्तत्त्वम् ऋग्वेदस्वरूपम् श्रीमहाकाली प्रीत्यर्थम् धर्मार्थम् जपे विनियोगः
खड्गम् चक्रगदेषु चापपरिखान् शूलम् भुषुण्डीम् शिरः शङ्खम् सन्दधतीम् करैस्त्रिनयनाम् सर्वाङ्गभूषाराम् नीलाश्मद्युतिमास्य पाददशकाम् सेवे महाकालिकाम् यामस्तौ स्वपिते हरौ कमलजो हन्तुम् मधुम् कैटभम् ॐ नमश्चण्डिकायै ॐ ऐं मार्कण्डेय उवाच सावर्णिः सूर्यतनयो यो मनुः कथ्यते स्तमः निशामय तदुत्पत्तिम् विस्तराद्गदतो मम महामायानुभावेन यथा मन्वन्तराधिपः स बभूव महाभागः सावर्णिस्तनयो रवेः स्वारोजिषेऽन्तरे पूर्वम् चैत्रवंशसमुद्भवः सुरथो नाम राजाभूत्समस्ते क्षितिमण्डले तस्य पालयतः सम्यक् प्रजाः पुत्रानि वौरसान् बभूवुश्शत्रवो भूपाः कोलाविध्वंसिनस्तदा तस्य तैरभवद्युद्धमतिप्रबलदण्डिनः न्यूनैरपि सतैर्युद्धे कोलाविध्वंसिभिर्जितः तदस्वपुरमायातो निजदेशाधिपोऽभवत् आक्रान्तः स महाभागस्तैस्तदा प्रबलारिभिः अमात्यैर्बलिभिर्दुष्टैर्दुर्बलस्य दुरात्मभिः कोशो बलम् चापहृतम् तत्रापि स्वपुरे ततः ततो मृगयया व्याजेन हृतस्वाम्यः स भूपतिः एकाकी हयमारुह्य जगामगहनम् वनम् स तत्राश्रममद्राक्षे द्विजवर्यस्य मेधसः प्रशान्तश्वापदाकीर्णम् मुनिशिष्योपशोभितम् तस्थौ कञ्चित्सकालम् च मुनिना तेन सत्कृतः इतश्चेतश्च विचरम् तस्मिन्मुनिवराश्रमे सोचिन्तयत्तदा तत्र ममत्वाकृष्टमानसः मत्पूर्वैः पालितम् पूर्वम् मया हीनम् पुरम् हि तत् मद्भृत्यैस्तैरसद्वृत्तैर्धर्मतः पाल्यते न वा न जाने स प्रधानो मे शूरो हस्ति सदा मदः मम वैरिवशं यातः कान् भोगानुपलप्स्यते ये ममानुगता नित्यम् प्रसादधनभोजनैः अनुवृत्तिम् ध्रुवन्तेद्या कुर्वन्त्यन्यमहेभृताम् असम्यग्व्ययशीलैस्तैः कुर्वद्भिः सततम् व्ययम् सञ्चितः सोऽतिदुःखेन क्षयम् कोशो गमिष्यति